श्रीमन्नारायणीयं दशकं 28 लक्ष्मी स्वयंवरः अमृत प्रादुर्भावः च गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतत्सुसुरासुरेषु जाता सुरभिस्तामृषिषु न्यधास्त्रिदामन् हयरत्नमभूदथे भरत्नं द्युतरुश्चाप्सरसत्सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्ताममरादयोन्वभूषन् वरणस्रजमात्तभृङ्गनादां ददती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वां कलिलव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावाम् त्वदुरो विलसक्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश नारायण अखिल गुरो भगवान् नमस्ते।